फोर्थ श्लोक न सांख्यं न सांख्यं न शैवं न शैवं न तत्पाञ्चरात्रं न तत्पाञ्चरात्रं न जैनं न जैनं न मीमांसकादेर्मतं वा न मीमांसकादेर्मतं वा विशिष्टानुभूत्या विशुद्धात्मकत्वात् तदेकोऽवशिष्टः शिवः केवलोऽहम् तदेकोऽवशिष्टः शिवः केवलोऽहम् विथ ट्यून न सांख्यं न शैवं न तत्पाञ्चरात्रं न सांख्यं न शैवं न तत्पाञ्चरात्रं न जैनं न मीमांसकादेर्मतं वा न जैनं न मीमांसकादेर्मतं वा विशिष्टानुभूत्या विशुद्धात्मकत्वात् विशिष्टानुभूत्या विशुद्धात्मकत्वात् तदेकोऽवशिष्टः शिवः केवलोऽहम् तदेकोऽवशिष्टः शिवः केवलोऽहम् फुल श्लोक न सांख्यं न शैवं न तत्पाञ्चरात्रं न जैनं न मीमांसकादेर्मतं वा विशिष्टानुभूत्या विशुद्धात्मकत्वात् तदेकोऽवशिष्टः शिवः केवलोऽहम् तदेकोऽवशिष्टः शिवः केवलोऽहम्